इतः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् आराध्यं हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कदाकृतपुण्यः प्रभवति तनीयां पांसुं तव चरणपङ्केरुभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं शौरिः कथनमपि सहस्रेण शिरसां हरसंशुद्ध्यैनं भजति वसितोऽतोलनविधिम् अविद्यानाम् अन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यान्तवकमकरन्दस्तुतिजुरी दरिद्राणां चिन्तामणिगुणनिकजन्मजलदौ निमग्नानां दंष्ट्रां मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभित्यभिनया भयातातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणारेव निपुणौ हरिस्त्वाम् आराध्य प्रणतजनसौभाग्यजननीं पुराणारी भूत्वा कुलविभुमपि क्षोभमनयत् स्मरोमि त्वां नत्वा रतिनयनलेभ्येन वपुषा मुनीनाम्